अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनीव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनीव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदते वादने मुरारे प्रेमत्रपाप्रणीहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। मुग्धा मुहुर्विदते वादने मुरारे प्रेमत्रपाप्रणीहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेयः सा मे श्रियं दिशतु सागरसम्भवायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनाज्ञतन्त्रम् आककेकरस्थिताकनीकपाक्षमनेत्रम् भूत्यल्भवेन्मम भुजङ्गशयाङ्गनाया आमीलताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनाज्ञतन्त्रम् आकेकरस्थिताकनिकापाक्षनेत्रम् भूत्यै भवेन्माम भुजङ्गशयङ्गनायाः। भावेन्तरामुदचिताबश्रिता कौस्तुभेयः हारेव जीवहरिनिलामयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमहतु नेकामललयायाः। भावन्तरे मधुजिताः श्रिता कौस्तुभेयः हारवनीनिया हरिनिजालया विभति कामप्रदा भगवतोपकटेक्षमाला कल्याणमाहतु मे कमललायः। कालम्बुदालिललितो रसिकातटे भरः दारम्भरे स्फुरति या तदीददाङ्गनेव मातुः समस्तजगतां मधुवन्यमूर्ति भद्राणि मे दिशतु भागरनन्दनायाः। कालम्बुदालिललितो रसिकाटटैभरः दारम्भरे स्फूर्तिया तदिङ्गनेव माता समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रदमातकालु यत्प्रभावयेत् माङ्गल्यभैजमधुमातिनि नम्रतानि मय्या पटेस्तदतिमन्तरमीक्षसन्द्रम् मण्डालयैश्च माकर्यकङ्कणायाः
प्राप्तं पदं प्रदमात्मखालु यत्प्रभवात् माङ्गल्यबाजि मधुमन्तिनि मामतेन मय्यापटे तदैमन्तनमीक्षसुन्दम् मण्डालसञ्चमकरैकिलकङ्कनायाः विश्वामरीन्द्रापदविभ्रमदण्डकाशम् आनन्दहेतुरधिकं मुराविद्वेषपि इष्णानि दत्तु मयि क्षणामिलाक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः विश्वामरीन्द्रपदवीभ्रमदण्डकाशम् आनन्दहेतुरधिकं मुराविद्वेषोऽपि इष्णानि सीदतु मयि क्षणामिकाशनार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमयतोऽपि यया दयार्धा दृष्ट्या त्रिविष्टापपदं सुलभं लभन्ते दृष्टा परिष्ट्रा कमलोदरदीप्तिरिष्टम् पुष्टिं करिष्ठा मम पुष्करविष्टरायाः इष्टाविशिष्टमयतायोऽपि यया दयाद्रा दृष्ट्या त्रिविष्टापपदं सुलभं लभन्ते दृष्टा परिष्ट्रा कमलोदरदीप्तिरिष्टाम् पुष्टिं कृष्टात मम पुष्करविष्टरायाः दया दयायनुपवानुद्रवन्निमाम्बूधरम् अस्मिन्न किञ्चन विहाङ्गसि सौविशाने दुष्कर्म घर्ममपि नाय चिराय दूरम् नारायण प्रणायिनि नारायम्बुवाः दया दयायनुपवानुदवीनमम्बुधारम् अस्मिन्न किञ्चन विहानिगसिषौ विशाने दुष्कर्म गर्ममपानीय चिराय दूरम् नारायण प्रणायिनि नायनाम्बुवाः गिरे देवतेति गरुडध्वज सुन्दरिति साकारमृतसाशिशेखरवराभेति गिरेडवतीति गरुडध्वज सुन्दरिति साकम्बरीति शशिशेखरवालभेति सृष्टिस्थितिप्रलयकेलिषु संस्थियातैः तस्यै नमस्त्रिभुवनैकगुरुस्त्रोणैः सृष्टिस्थितिपालयकेलिषु संस्थयायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकामफलप्रस्तुतै रत्स्यै नमोऽस्तु रमण्यगुणाम्रव्यायै शक्त्यै नमोऽस्तु शतपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभयै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै
नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयपारायै नमोऽस्तु शृङ्गारयुद्धवल्लभायै नमोऽस्तु देवै भृगनन्द्यायै नमोऽस्तु विनिरोरुरसिशास्तितैः नमोऽस्तु लक्ष्मै कमलायै नमोऽस्तु दामोदरवल्लभैः नमोऽस्तु काण्ठै कमलेक्ष्णन्यायैः नमस्तु भीतायै भुवनप्रस्तुत्यै नमोऽस्तु भूतै भुवनाप्रस्तुत्यै नमोऽस्तु देवादिभिरार्चितायै नमोऽस्तु नन्दनात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभावनि सरोहुकानि तद्वन्दनानि दुरितहरणोद्यतानि मामेव मातरनिशं कलयातनुमन्य यत्कटाक्षसमुपासनवेदिः सेवाक्षया सकलार्थसम्पदाः सन्तानोति वशाज्ञज्ञानमनाशैः त्वं मुरारिहृदयेश्वरीं भजे सरसासिजानिलय सरोजहस्ते द्वालातमां सुखगन्धमलाय शोभे भगवती हरिवल्लभे मनोज्ञत्रिभुवनभूतकरि प्रसादमह्यम् दिग्हसिस्तिभिः कनककुम्भमुखवस्त्राता स्वर्वाहिनी विमलचारुजलाप्लुताङ्गीं प्रतार्नमामि जगतां जनानिमशेषलोकादिनाद गृहिणीम् अमर्तिताब्धिपूर्तिम् कमले कमलाक्षवल्लभे त्वं करुणापुरातरङ्गितैरपाङ्गैः अलोकाय मम किञ्चनानं प्रथमं परार्थं कृतं दयायै कमले कमलाक्षवल्लभे त्वं करुणापुरातरङ्गितैर्पराङ्गीः आलोकय मम किञ्चनानं प्रथमं परार्थं कृतं दयायै स्तुवन्ति ये स्तुतिभिरामिभिरवानमाहम् त्रैमायिं त्रिभुवनमात्रं रामं गुणैधिकगुणान्तरभाग्यभागिनो भवन्ति ते भुवि बुद्धा भावितस्यै स्तुवन्ति ये स्तुतिभिरामिभिरवह्नमानं त्रायीमहिं त्रिभुवनमातरं रामम् गुणाधिका गुणान्तरभाग्यभागिनो भवन्ति ते भुवि बुधा भावतस्यै भवन्ति ते भुवि बुधा भावतस्यै भवन्ति ते भुवि बुधा भावितस्यै
इति श्रीमच्छङ्कराचार्यकृता श्रीकणकधारस्तोत्रम् सम्पूर्णम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनीव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनीव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदते वादने मुरारे प्रेमत्रपाप्रणीहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। मुग्धा मुहुर्विदते वादने मुरारे प्रेमत्रपाप्रणीहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनाज्ञतन्त्रम् आककेकरस्थिताकनीकपाक्षमनेत्रम् भूत्यल्भवेन्मम भुजङ्गशयाङ्गनाय आमीलताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनाज्ञतन्त्रम् आकेकरस्थिताकनिकापाक्षनेत्रम् भूत्यै भवेन्माम भुजङ्गशयङ्गनायाः। भावेन्तरामुदचिताबश्रिता कौस्तुभेयः हारेव जीवहरिनिलामयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमहतु नेकामललयायाः। भावन्तरे मधुजिताः श्रिता कौस्तुभेयः हारवलीनिया हरिनिजालया विभति कामप्रदा भगवतोपकटेक्षमाला कल्याणमाहतु मे कमललायः। कालम्बुदालिललितो रसिकातटे भरः दारम्भरे स्फुरति या तदीददाङ्गनेव मातुः समस्तजगतां मधुवन्यमूर्ति भद्राणि मे दिशतु भागरनन्दनायाः। कालम्बुदालिललितो रसिकाटटैभरः दारम्भरे स्फूर्तिया तदिङ्गनेव माता समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रदमात कालु यत्प्रभावयेत्
माङ्गल्यभैजमधुमातिनि नम्रतानि मय्या पटेस्तदतिमन्तरमीक्षसन्द्रम् मण्डालयैश्च माकर्यकङ्कणायाः प्राप्तं पदं प्रथमात्मखालु यत्प्रभवात् माङ्गल्यबाजिमधुमन्तिनि मामतेन मय्या पटे तदैमन्तनमीक्षसन्दम् मण्डालसञ्चमकरैकिलकङ्कणायाः विश्वामरीन्द्रापदविभ्रमदण्डकाशम् आनन्दहेतुरधिकं मुराविद्वेषपि इष्णानि दत्तु मयि क्षणामिलाक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः विश्वामरीन्द्रपदवीभ्रमदण्डकाशम् आनन्दहेतुरधिकं मुराविद्वेषोऽपि इष्णानि सीदतु मयि क्षणामिकाशनार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमयतोऽपि यया दयार्धा दृष्ट्या त्रिविष्टापपदं सुलभं लभन्ते दृष्टा परिष्ट्रा कमलोदरदीप्तिरिष्टम् पुष्टिं करिष्टा मम पुष्करविष्टरायाः इष्टाविशिष्टमयतायोऽपि यया दयाद्रा दृष्ट्या त्रिविष्टापपदं सुलभं लभन्ते दृष्टा परिष्ट्रा कमलोदरदीप्तिरिष्टाम् पुष्टिं कृष्टात मम पुष्करविष्टरायाः दया दयायनुपवानुद्रवन्निमाम्बूधरम् अस्मिन्न किञ्चन विहाङ्गसि सौविशाने दुष्कर्म घर्ममपि नाय चिराय दूरम् नारायण प्रणायिनि नारायम्बुवाः दया दयायनुपवानुदवीनमम्बुधारम् अस्मिन्न किञ्चन विहानिगसिषौ विशाने दुष्कर्म गर्ममपानीय चिराय दूरम् नारायण प्रणायिनि नायनाम्बुवाः गिरे देवतेति गरुडध्वज सुन्दरिति साकारमृतसाशिशेखरवराभेति गिरेडवतीति गरुडध्वज सुन्दरिति साकम्बरीति शशिशेखरवालभेति सृष्टिस्थितिप्रलयकेलिषु संस्थियातैः तस्यै नमस्त्रिभुवनैकगुरुस्त्रोणैः सृष्टिस्थितिप्रलयकेलिषु संस्थयायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकामफलप्रस्तुतै रत्स्यै नमोऽस्तु रमण्यगुणाम्रव्यायै शक्त्यै नमोऽस्तु शतपात्रनिकेतनायै
पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभयै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयपारायै नमोऽस्तु शृङ्गारयुद्धवल्लभायै नमोऽस्तु देवै भृगनन्द्यायै नमोऽस्तु विडिरूरुरसिशास्तितैः नमोऽस्तु लक्ष्मै कमलायै नमोऽस्तु दामोदरवल्लभैः नमोऽस्तु काण्ठै कमलेक्ष्णन्यायै नमस्तु भीतायै भुवनप्रस्तुत्यै नमोऽस्तु भूतै भुवनाप्रस्तुत्यै नमोऽस्तु देवादिभिरार्चितायै नमोऽस्तु नन्दनात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभावनि सरोहुकानि तद्वन्दनानि दुरितहरणोद्यतानि मामेव मातरनिशं कलयातनुमन्य यत्कटाक्षसमुपासनवेदिः सेवाक्षया सकलार्थसम्पदाः सन्तानोऽतिवशाज्ञज्ञानमनाशैः त्वं मुरारिहृदयेश्वरीं भजे सरसासिजानिलय सरोजहस्ते द्वालातमां सुखगन्धमलाय शोभे भगवती हरिवल्लभे मनोज्ञत्रिभुवनभूतकरि प्रसादमह्यम् दिग्हसिस्तिभिः कनककुम्भमुखवस्त्राता स्वर्वाहिनी विमलचारुजलाप्लुताङ्गीं प्रतार्नमामि जगतां जनानिमशेषलोकादिनाद गृहिणीम् अमर्तिताब्धिपूर्तिम् कमले कमलाक्षवल्लभे त्वं करुणापुरातरङ्गितैरपाङ्गैः अलोकाय मम किञ्चनानं प्रथमं परार्थं कृतं दयायै कमले कमलाक्षवल्लभे त्वं करुणापुरातरङ्गितैर्पराङ्गीः आलोकय मम किञ्चनानं प्रथमं परार्थं कृतं दयायै स्तुवन्ति ये स्तुतिभिरामिभिरवानमाहम् त्रैमायिं त्रिभुवनमात्रं रामं गुणैधिकगुणान्तर भाग्यभागिनो भवन्ति ते भुवि बुद्धा भावितस्यै स्तुवन्ति ये स्तुतिभिरामिभिरवह्नमानं त्रायीमहिं त्रिभुवन मातरं रामम्
गुणाधिका गुरान्तरभाग्यभागिनो भवन्ति ते भुवि बुधा भावतस्यै भवन्ति ते भुवि बुधा भावतस्यै भवन्ति ते भुवि बुधा भावितस्यै इति श्रीमच्छङ्कराचार्यकृता श्रीकणकधारस्तोत्रम् सम्पूर्णम्। अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनीव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनीव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदते वादने मुरारे प्रेमत्रपाप्रणीहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। मुग्धा मुहुर्विदते वादने मुरारे प्रेमत्रपाप्रणीहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेयः सा मे श्रियं दिशतु सागरसम्भवायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनाज्ञतन्त्रम् आककेकरस्थिताकनीकपाक्षमनेत्रम् भूत्यल्भवेन्मम भुजङ्गशयाङ्गनाय आमीलताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनाज्ञतन्त्रम् आकेकरस्थिताकनिकापाक्षनेत्रम् भूत्यै भवेन्माम भुजङ्गशयङ्गनायाः। भावेन्तरामुदचिताबश्रिता कौस्तुभेयः हारेव जीवहरिनिलामयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमहतु नेकामललयायाः। भावन्तरे मधुजिताः श्रिता कौस्तुभेयः हारवलिनिया हरिनिजालया विभति कामप्रदा भगवतोपकटेक्षमाला कल्याणमाहतु मे कमललायः। कालम्बुदालिललितो रसिकातते भरः दारम्भरे स्फुरति या तदीददाङ्गनेव मातुः समस्तजगतां मधुवन्यमूर्ति भद्राणि मे दिशतु भागरनन्दनाय। कालम्बुदालिललितो रसिकाटतैभर
दारम्बरे स्फूर्तिया तदिङ्गनेव माता समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रदमात कालु यत्प्रभावैत् माङ्गल्यभैजमधुमातिनि नम्रतानि मय्यापटेस्तदतिमन्तरमीक्षसन्द्रम् मण्डालयैश्च माकर्यकङ्कणायाः प्राप्तं पदं प्रदमात्मखालु यत्प्रभवात् माङ्गल्यबाजिमधुमन्तिनि मामतेन मय्यापटे तदैमन्तनमीक्षसन्दम् मण्डालसञ्चमकरैकिलकङ्कणायाः विश्वामरीन्द्रापदविभ्रमदण्डकाशम् आनन्दहेतुरधिकं मुराविद्वेषपि इष्णानि दत्तु मयि क्षणामिलाक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः विश्वामरीन्द्रपदवीभ्रमदण्डकाशम् आनन्दहेतुरधिकं मुराविद्वेषोऽपि इष्णानि सीदतु मयि क्षणामिकाशनार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः इष्टाविशिष्टमयतोऽपि यया दयार्धा दृष्ट्या त्रिविष्टापपदं सुलभं लभन्ते दृष्टा परिष्ट्रा कमलोदरदीप्तिरिष्टम् पुष्टिं करिष्ठा मम पुष्करविष्टरायाः इष्टाविशिष्टमयतायोऽपि यया दयाद्रा दृष्ट्या त्रिविष्टापपदं सुलभं लभन्ते दृष्टा परिष्ट्रा कमलोदरदीप्तिरिष्टाम् पुष्टिं कृष्टात मम पुष्करविष्टरायाः दयादयायनुपवानुद्रवन्निमाम्बूधरम् अस्मिन्न किञ्चन विहाङ्गसि सौविशाने दुष्कर्म घर्ममपि नाय चिराय दूरम् नारायण प्रणायिनि नारायम्बुवाः दया दयायनुपवानुदवीनमम्बुधारम् अस्मिन्न किञ्चन विहानिगसिषौ विशानि दुष्कर्म गर्ममपानीय चिराय दूरम् नारायण प्रणायिनि नायनाम्बुवाः गिरे देवतेति गरुडध्वज सुन्दरिति साकारमृतसाशिशेखरवराभेति गिरेडवतीति गरुडध्वज सुन्दरिति साकम्बरीति शशिशेखरवालभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितैः तस्यै नमस्त्रिभुवनैकगुरुस्त्रोणैः सृष्टिस्थितिप्रलयकेलिषु संस्थयायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै
श्रुत्यै नमोऽस्तु शुभकामफलप्रस्तुतै रत्स्यै नमोऽस्तु रमण्यगुणामृव्यायै शक्त्यै नमोऽस्तु शतपात्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभयै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयपारायै नमोऽस्तु शृङ्गारयुद्धवल्लभायै नमोऽस्तु देवै भृगनन्द्यायै नमोऽस्तु विडिरूरुरसिशास्तितैः नमोऽस्तु लक्ष्मै कमलायै नमोऽस्तु दामोदरवल्लभैः नमोऽस्तु काण्ठै कमलेक्ष्णन्यायै नमस्तु भीतायै भुवनप्रस्तुत्यै नमोऽस्तु भूतै भुवनाप्रस्तुत्यै नमोऽस्तु देवादिभिरार्चितायै नमोऽस्तु नन्दनात्मजवल्लभयै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभावनि सरोहुकानि तद्वन्दनानि दुरितहरणोद्यतानि मामेव मातरनिशं कलयातनुमन्य यत्कटाक्षसमुपासनवेदिः सेवाक्षया सकलार्थसम्पदाः सन्तानोऽतिवशाज्ञज्ञानमनाशैः त्वं मुरारिहृदयेश्वरीं भजे सरसासिजानिलय सरोजहस्ते द्वालातमां सुखगन्धमलाय शोभे भगवती हरिवल्लभे मनोज्ञत्रिभुवनभूतकरि प्रसादमह्यम् दिग्हसिस्तिभिः कनककुम्भमुखवस्त्राता स्वर्वाहिनी विमलचारुजलाप्लुताङ्गिम् प्रतानमामि जगतां जनानिमशेषलोकदिनाद गृहिणीम् अमर्तिताब्धिपूर्तिम् कमले कमलाक्षवल्लभे त्वं करुणापुरातरङ्गितैरपाङ्गैः अलोकाय मम किञ्चनानं प्रथमं परार्थं कृतं दयायै कमले कमलाक्षवल्लभे त्वं करुणापुरातरङ्गितैर्पराङ्गैः आलोकय मम किञ्चनानं प्रथमं परार्थं कृतं दयायै स्तुवन्ति ये स्तुतिभिरामिभिरवानमाहम् त्रैमायिं त्रिभुवनमात्रं रामं गुणैधिकगुणान्तर भाग्यभागिनो
भवन्ति ते भुवि बुद्धा भावितस्यै स्तुवन्ति ये स्तुतिभिरामिभिरवह्नमानं त्रायीमहिं त्रिभुवन मातरं रामम् गुणाधिका गुरान्तरभाग्यभागिनो भवन्ति ते भुवि बुधा भावतस्यै भवन्ति ते भुवि बुधा भावतस्यै भवन्ति ते भुवि बुधा भावितस्यै इति श्रीमच्छङ्कराचार्यकृता श्रीकनकधारस्तोत्रम् सम्पूर्णम्।